नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म अद्य वयं शिशुपालवध महाकाव्यस्य प्रथम सर्गस्य प्रश्नोत्तरस्य चतुर्थ भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। मनीषिणः के विद्वांसः साधवः केषां गृहं गच्छन्ति यस्मात् सम्मानं प्राप्नुवन्ति तथा ये पुण्यवन्तः भवन्ति तेषां गृहं गच्छन्ति। अपुण्यकृतवतां जनानां गृहं के नैव यान्ति साधवः। नारदं कः पर्यपूजयत् श्रीकृष्णः। श्रीकृष्ण दृष्ट्या पूज्यः कः नारदः। प्रेम्णा पुण्यवतां गृहान् के गच्छन्ति साधवः। नारद दृष्ट्या पुण्यपुरुषः कः भवति श्रीकृष्णः। पुण्यपुरुषकरणात् कः कस्य गृहम् आयात् नारदः श्रीकृष्णस्य गृहम्। तुषारपर्वतः कः हिमालयपर्वतः। अंजनशब्दस्यार्थः कः कज्जलः। अंजनपर्वतः कः नीलगिरिपर्वतः। तुषारपर्वतसमानः कः नारदः। अंजनपर्वतसमानः कः श्रीकृष्णः। तुषारांजनपर्वततुल्यौ कौ आस्तां नारद श्रीकृष्णौ मुनिः कः नारदः। चिरंतनमुनिः कः श्रीकृष्णः। प्राचीनमुनिः कः श्रीकृष्णः। बदरिकाश्रमे कः बहुकालं यावत् तपः अकरोत् नारायणः। बहुकाला तपस्या कारणात् नारायणं किं वदन्ति चिरंतनमुनिः। प्रथम सर्गे केषां पर्वतानां विषये माघः आलोचयत्। हिमालय नीलगिरि सुमेरु विंध्य पर्वतानां विषये महानीलः कः इंद्रनीलः। अतः उच्यते सिंहलस्था करोद्भूता महानीलस्तुते स्मृता। शीलाका पाषाणः अथवा प्रस्तरम्। रुचः शब्दस्यार्थः कः कान्तयः। कंसक्रूश कः श्रीकृष्णः। विष्टरम् इत्युक्ते किम् आसनम्। निषेधितवान् इत्यस्यार्थः कः उपविष्टवान्। कंसारी कः श्रीकृष्णः। सायंकालीन चंद्रशोभां कः अचुचुरत् नारदः। महानील शोभां कः अधरत् श्रीकृष्णः। श्रीकृष्णः कस्य शोभां अचुचुरत् महानीलस्य। अभिराम शब्दस्यार्थः कः सौंदर्यम् अथवा शोभा। विधाय इत्यत्र धातु कः धा धातुः दुदाय धारण पोषणयोः इति। अपचिति शब्दस्यार्थः कः पूजा। यज्ञप्रियः कः श्रीकृष्णः। यज्वनां प्रियदेवः
कः भवति विष्णोः महानुभावाः के भवन्ति महात्मनः परिचर्या का सेवा महात्मनः कस्यां संतुष्टाः भवन्ति सेवायां सेवार्थिनः के भवन्ति महात्मनः विध्यनुगुणं यज्ञकर्तरि कः देवः संतुष्यति विष्णोः श्रीकृष्णः विध्यनुगुणं कम् अपूजयत् नारदम् श्रीकृष्णः कम् पूजयित्वा संतुष्यत् नारदम् नितान्तम् इत्युक्ते किं नितराम् अत्यर्थम् परिचर्यया के वशीभूताः भवन्ति महात्मनः श्रीकृष्ण पूजायां कः अत्यन्तम् अप्रीयता नारदः अशेष शब्दस्यार्थः कः अनेकः अथवा सकलम् अशेष तीर्थोपहृतः इत्यस्यार्थः कः समस्त तीर्थानिताः कमंडलूं कः अधरत् नारदः कमंडलौ तीर्थजलं कः संस्थापयत् नारदः वृष्णी कः श्रीकृष्णः इरीताः इत्यस्य अर्थः कः कथिताः अघः कः पापः ओघ शब्दस्यार्थः कः समूहः पटीयसी इत्युक्ते किं नितरां समर्थाः मूर्ध्नि का शिरः हरिः कः विष्णोः आपः इत्यस्याः अर्थः कः जलानि कः नारदात् जलम अग्रहीत श्रीकृष्णः कीदृशं जलम नारदः अददात् तीर्थजलम कस्य सृष्टिः सर्वादौ जाता जलस्य अतः उच्यते मनुस्मृतौ आपः एव ससर्जादौ अपशब्दः कस्मिन् लिंगे अस्ति नित्यस्त्रीलिंगे बहुवचने अघौघ विध्वसकं किं भवति जलम कांचनमित्युक्ते किं सुवर्णः अम्बूदः कः मेघः श्रीकृष्णस्य शरीरस्य वर्णः कीदृशः आसीत् कृष्णवर्णः जिगाय अत्र लकारः कः लिट् लकारः अम्बूद समानं शरीरं कस्य आसीत् श्रीकृष्णस्य जम्बूजनितश्रीः का सिंहासनम् सुवर्णपर्वतः कः सुमेरुपर्वतः अद्य एतावत्पर्यन्तं चतुर्थभागस्य विषये वयम् आलोचनां कृतवन्तः श्वः पंचमभागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।